श्रीमंतम चमु कृष्णशास्त्री महोदयम निवेदयामि प्रास्ताविकं भाषणं करोतु इति। पूजनीयाः श्री वीरेशानंद महाराजाः, श्री सुरेश महोदय, रामकृष्ण महोदय, सभायां उपस्थिताः मातरः भगिन्यः तथा च संस्कृत विश्वविद्यालयानां पूर्वकुलपतयः, भारतशासनस्य पूर्वसचिवाः, संस्कृत विद्वांसः, अन्ये च भ्रातरः, अस्मिन्नेव महानगरे संभाषण आंदोलनस्य संभाषण शिबिरस्य प्रारंभः अभवत्। सः प्रारंभः अभवत् इति ह्यः एव कश्चन मां स्मारितवान्। कश्चन दूरभाषां कृत्वा पृष्टवान्, महोदय मम नाम स्मरति वा? एकाशीतितमे वर्षे भवान् मम गृहम् आगच्छति स्म, वृष्ट्याम् आर्द्रः भूत्वा सैकल्यानेन आगच्छति स्म इति। सः उक्तवान् प्रथमसम्भाषणशिबिरस्य छात्रः अहम् इति। तदा अहम् उक्तवान् प्रथमसम्भाषणशिबिरस्य न, भवान् द्वितीयसम्भाषणशिबिरस्य छात्रः इति। हनुमन्तनगरे द्वितीयसम्भाषणशिबिरमासीत्, जयनगरे प्रथमसम्भाषणशिबिरमासीत्। जनार्दन हेगडे महोदयः कृष्णशास्त्री मिलित्वा तदा प्रथमशिबिरं चालितवन्तौ। एवम् आरब्धं शिबिरचक्रं 35 वर्षाणाम् अनन्तरम् इदानीं संभाषणशिबिरचालने प्रशिक्षणं प्राप्तवन्तः 35 देशेषु सन्ति। एवं केनचित् केचन जनाः कार्ये निमित्तभूताः भवन्ति, तथा भगवतः एतस्मिन् कार्ये निमित्तभूताः केचन आरम्भं कृतवन्तः, अनन्तरं निमित्तभूताः बहवः एतत् कार्यं विश्वे सर्वत्र नीतवन्तः। इदानीम् एतत् किञ्चन वैचारिकम् आन्दोलनम्, केवलम् अद्य एतत् भाषा आन्दोलनरूपेण न स्थितम्। यदा कार्यारम्भः अभवत् तदा संस्कृतभारती इति संस्थायाः नाम न आसीत्। वयमेतत् उक्तवन्तः संस्कृतसम्भाषण आन्दोलनम्। यद्यपि हिन्दूसेवा प्रतिष्ठानस्य संस्कृतविभागः आश्रयदाता आसीत्, तथापि वयम् आन्दोलनं वदामस्म संस्कृतसम्भाषण आन्दोलनम्। एवम् आरम्भे यत् सम्भाषण आन्दोलनम् आसीत्, तदान्दोलनम् इदानीं किञ्चन वैचारिक आन्दोलनरूपं प्राप्नुवत् अस्ति। किं वैचारिकम् आन्दोलनम्? भाषा केवलं विचाराभिव्यक्तये न, विचाराभिव्यक्तिः विचाराणाम् आदानप्रदानं यदि भाषायाः उद्देशं केवलम् अस्ति तर्हि अन्यभाषा अपि अस्ति। कन्नडभाषया अपि विचाराणाम् आदानप्रदानं भवति, तमिळ्भाषया भवति, हिन्दीभाषया भवति, स्पेनिश् भाषया भवति, संस्कृतेन किमर्थम्? तत् विचाराणाम् आदानप्रदानं संस्कृतेन समीचीनतरं कर्तुं शक्यते इति वक्तुं शक्नुमः, परन्तु तदेव केवलं लक्ष्यं न। भाषामाध्यमेन ततोपि उन्नतं किञ्चित्, विशेषतया संस्कृतभाषामाध्यमेन।
सर्वासां भाषाणां माध्यमेन मानवः विकासं प्राप्नुयात्, भाषाणां माध्यमेन व्यक्तिजीवने, कुटुंबजीवने, समाजजीवने, राष्ट्रजीवने सामरस्यं भवेत्, भाषाणां माध्यमेन न केवलं सामरस्यं अपि तु समृद्धिः अपि भवेत्, सामर्थ्यमपि वर्धेत। परन्तु संस्कृतेन साधनीयम् अन्यत् किञ्चन विशिष्टम् अस्ति। तत्किञ्चित् ऐतिहासिक कर्तव्यरूपेण अपि अस्ति। यतः एषा या संस्कृतभाषा अस्ति, सा संस्कृतभाषा सृष्ट्याः आदितः आरभ्य अद्यपर्यन्तम्, यदा मानवानां सृष्टिः जाता, यदा मानवः वक्तुम् आरम्भमकरोत्, तदारभ्य अद्यपर्यन्तम् एषा भाषा अस्ति। आरम्भतः अद्यपर्यन्तं भगवतः मुखात् यदा मन्त्राणाम् उच्चारणम् अभवत् तदारभ्य एषा भाषा अस्ति। अस्याः भाषायाः माध्यमेन एव एतस्यां भारतभूम्यां जीवनविकासः अभवत्, तत्त्वविकासः अभवत्, धर्मविकासः अभवत्, राष्ट्रजीवनस्य, समाजजीवनस्य, लोकजीवनस्य सर्वेषां मुखानां विकासः अभवत् अस्याः भाषायाः माध्यमेन। भारतस्य उत्थानस्य अधःपतनस्य च साक्षीरूपेण अस्ति एषा भाषा। भारतस्य संस्कृत्याः उन्नतेः अवनतेः साक्षीरूपेण अस्ति एषा भाषा। सर्वासां भाषाणां पोषिकारूपेण अस्ति एषा भाषा। सर्वेषां वाङ्मयानां पोषिकारूपेण अस्ति एषा भाषा। अत्रत्याः भारतभूम्याः यदि काचित् शिक्षा इति आसीत्, सा शिक्षा आसीत् अनया भाषया। अर्थव्यवस्था आसीत् अनया भाषया। राज्यव्यवस्था आसीत् अनया भाषया। अहमेतत् न वदन्नस्मि यत् अनया एकया एव भाषया आसीत् इति, अहं न वदन्नस्मि, स्मर्यताम्। परन्तु एतस्याः भाषायाः प्रमुखभूमिका आसीत्। किञ्च आरम्भतः अद्यपर्यन्तं यदि एका भाषा आसीत्, अजस्रा, निरन्तरा, अविरता, अविच्छिन्ना आसीत्, सा एषा एकसूत्रीकरणभाषा एषा संस्कृतभाषा। भारतस्य सर्वस्य अपि ग्रामस्य, प्रत्येकम् अपि जनस्य यदि समाना काचित् भाषा अस्ति, सा एषा भाषा संस्कृतभाषा। अतः एतस्याः भाषायाः काचित् विशिष्टा भूमिका। अतः एव अस्माकं सर्वेषां रक्तस्य कणे कणे संस्काररूपेण विद्यमाना एषा भाषा। अतः एव एतस्याः भाषायाः श्रवणमात्रेण, एतया भाषया विद्यमानद्वेदतरङ्गाणां श्रवणमात्रेण अस्माकम् अन्तरङ्गे कश्चन प्रतिस्पन्दः भवति, कश्चन भावोद्वेगः भवति, कश्चन आन्तरिकसम्बन्धः भवति। न केवलम् एषा भाषा अस्मान् अद्य वर्तमानकाले उत्तेजयति, अपि तु अस्मान् तं भूतकालम् अपि नयति। बहूनां युगानां अस्माकं परम्परायाः, श्रेष्ठपरम्परायाः, उदात्तपरम्परायाः, पवित्रपरम्परायाः, क्षात्रपरम्परायाः, ब्राह्मपरम्परायाः, कीर्तिपरम्परायाः, शौर्यपरम्परायाः, त्यागपरम्परायाः स्मरणं कारयति एषा भाषा। अतः अस्याः भाषायाः किञ्चन विशिष्टं स्थानम्। अतः इदं भाषायाः पुनरुत्थानम् इत्युक्ते केवलं भाषायाः पुनरुत्थानमात्रं न,
तया भाषया सह संबद्धाः एकेपि विषयाः सन्ति एकेपि विचाराः सन्ति या कापि ज्ञान राशि अस्ति तस्य सर्वस्यापि पुनरुज्जीवनम् अपि च भिन्न भिन्न कारणैः इदानीं वर्तमानकाले देशस्य यः कश्चन विशिष्ट परिस्थितिः या काचित् निर्मिता अस्ति तादृश परिस्थिताः परिस्थितेः निर्माणे कारणानि बहूनि स्युः सार्धैकशतवर्षाणि यावत् वैदेशिकशिक्षानीतिः आसीत् तस्य परिणामः स्यात् बुद्धिः तमावृता स्यात् अथवा वैदेशिकशासनप्रभावेन उत्पन्नदास्यभावना स्यात् तत्पश्चादपि स्वतन्त्रभारतस्य भारतीय आत्मोचित शासननीतिः नासीत् इति कारणतः उत्पन्ना विकटपरिस्थितिः स्यात् एतस्य सर्वस्य परिणामतः अद्य दिशाशून्य शिक्षणव्यवस्था दिशाशून्य अर्थव्यवस्था दिशाशून्य सामाजिक चिन्तनम् इति कारणेन या या परिस्थितिः दुःस्थितिः उत्पन्ना तस्याः सर्वस्याः दुःस्थितेः निवारणाय भाविनि काले यानि यानि कार्याणि करणीयानि भवेयुः तेषां सर्वेषां कार्याणां मूलसूत्ररूपेण कुञ्चिकारूपेण इयं संस्कृतभाषा भूमिकां निर्वोढुं वक्ष्यति इति कश्चन काचित् विचारक्रान्तिः अद्य देशे सर्वत्र प्रचलति इदानीम् एतस्मिन् समये भोपाले कश्चन कार्यक्रमः प्रचलति लोकमन्थन् इति कार्यक्रमः प्रज्ञाप्रवाह भारतभवनम् इति संस्थाद्वयेन मिलित्वा सः कार्यक्रमः भोपाल नगरे समकाले सम्बन्धः अस्ति इत्यस्य अहं सामान्यम् उदाहरणं वदन्नस्मि लोककलानां लोकसाहित्यानां लोकसंस्कृतीनां माध्यमेन भारतस्य वर्तमानमानसिकजाड्यम् अपि च वैदेशिकप्रभावं कथं निष्कासयितुं शक्यते कथं वा अग्रिमकाले भारतस्य आत्मनः जागरणं कर्तुं शक्यते इति चिन्तनार्थं देशस्य नीतिनिर्णायकाः प्रबुद्धविचारकाः साहित्यकलासंस्कृतिक्षेत्रप्रमुखाः उपसहस्रं जनाः भोपाले सम्मिलन्ति तेषां सम्मुखे इदानीं सार्धत्रिवादनतः एकः कार्यक्रमः एकघण्टात्मकः कार्यक्रमः कः कार्यक्रमः शास्त्रसभा शास्त्रसभा वाक्यार्थसभा भवन्तः श्रुतवन्तः स्युः शृङ्गगिरौ शारदापीठे प्रतिवर्षं गणपति गणेशचतुर्थी सन्दर्भे अखिलभारतस्तरे शास्त्रसभा भवति काश्यां शास्त्रसभा भवति स्म भारतस्य यस्मात् कोणात् अपि कश्चन संस्कृतविद्वान् यदि किञ्चित् साधयितुमिच्छति जीवने महत्वाकांक्षया चिन्तयति तर्हि काशीं गत्वा काश्यां शास्त्रसभायां सर्वेषां विदुषां सम्मुखे प्रशंसापात्रं भूत्वा आगच्छेयम् इति चिन्तयति स्म शङ्कराचार्यमण्डलमिश्रयोः शास्त्रचर्चा कथां वयं जानीमः अद्य तु वर्क्शाप् सेमिनार् कान्फरेन्स् बहूनि भवन्ति रिसर्च् जर्नल्स् भवन्ति यस्मिन् काले कान्फरेन्स् नासीत् वर्क्शाप् नासीत् सेमिनार् नासीत् रिसर्च् इन्स्टिट्यूट् नासीत् रिसर्च् जर्नल् नासीत् इण्टर्नेट् नासीत्
तदा कथम भारतस्य जनाः ज्ञानक्षेत्रे विज्ञानक्षेत्रे हिमालय उत्तुंग शिखरं प्राप्तवन्तः आसन् केन माध्यमेन शास्त्र सभा माध्यमेन वाक्यार्थ सभा माध्यमेन शास्त्र चर्चा माध्यमेन विद्वांसः मिलित्वा शास्त्र चर्चां कुर्वन्ति स्म जय पराजय चिंतां विना मात्सर्यादि भावान विना तत्वचिंतन मात्रोद्देशेन शास्त्र चर्चां कुर्वन्ति स्म वाक्यार्थस्य चर्चां कुर्वन्ति स्म सा परंपराया क्षीणा जाता शास्त्र परंपराया तस्याः शास्त्र परंपराया उज्जीवनं करणीयं तत् तद्विषये जनाः न जानन्ति अद्यतन नीति निर्णायकाः न जानन्ति ते एतत् जानीयुः इति तदर्थम् अद्य इदानीं सार्धत्रिवादनतः चत्वारः मीमांसा शास्त्रज्ञाः मीमांसा शास्त्र विषये शास्त्रेष्वपि कठिनतमं शास्त्रम् इति परिगण्यते मीमांसा शास्त्रम् श्रोतारः सहस्रं जनाः अनधीत संस्कृताः परन्तु तथापि चत्वारः मीमांसा शास्त्रज्ञाः अद्य इदानीं सार्धत्रिवादनतः भोपाले शास्त्रचर्चायाः एकं उदाहरणं दर्शयन्ति किमर्थम् एतदेव एतस्य वैचारिकक्रान्त्याः चिन्तनस्य प्रारम्भः अभवत् इत्यस्य अहम् एकम् उदाहरणं तदर्थम् एकम् उदाहरणं भवतां सम्मुखे उपस्थापितवान् एतादृशानामपि नीतिनिर्णायकानामपि चिन्तने इदानीम् आगच्छत् अस्ति यत् भारतस्य या ज्ञानपरम्परा अस्ति शिक्षणपरम्परा अस्ति धर्मपरम्परा अस्ति एतस्याः पुनः आनेतव्यम् चिन्तनम् आरब्धमस्ति सेंट्रल बोर्ड ऑफ सेकेंडरी एजुकेशन चेयरमैन परह्यः चतुर्दिन पूर्वम् आगतः आसीत् चर्चा प्राचलत् शिक्षणे किं नूतनं करणीयम् न्यायशास्त्रस्य प्रथमग्रन्थः तर्कसङ्ग्रहः तर्कसङ्ग्रहस्य प्रार्थनाश्लोके बालानां सुखबोधाय इति वाक्यमस्ति तत्र व्याख्यानमस्ति कमेंट्रि मध्ये अधः बालानां बालः ग्रहणधारणपटुः बालः बालः ग्रहणे धारणे च पटुः भवति परन्तु वर्तमानशिक्षायां केवलं ग्रहणम् एकमेव अस्ति धारणविषये वर्तमानशिक्षणे नास्ति प्रयत्नः नास्ति वस्तुतः ग्रहणापेक्षयापि धारणम् अधिकं महत्वभूतम् धारणे अवधानं भवति ग्रहणं तु भवत्येव यदपेक्षितं फोकस् इति तद् नास्ति तद् कथम् आनेतव्यं चर्चा प्राचलत् किमर्थमहम् एतद् उदाहरणम् उक्तवान् ये चिन्तकाः सन्ति उत्तमस्थानेषु उपविष्टाः सन्ति तेषामपि इदानीं विचारः अन्ते सर्वे विश्वे सर्वत्र भ्रमणं कृत्वा अन्ते पुनः अत्रैव आगच्छन्तः सन्ति संस्कृतवाङ्मये यत् ज्ञानमस्ति संस्कृतवाङ्मये या व्यवस्था अस्ति अत्र यत् विज्ञानमस्ति एतन्माध्यमेन भविष्यतः भारतस्य नवनिर्माणं करणीयं भवेत् इति वैचारिकक्रान्त्याः पुनरारम्भः जातः अस्ति अतः एतत् भाषा आन्दोलनं संस्कृतसम्भाषण आन्दोलनम् इदानीं संस्कृतसम्भाषण आन्दोलनरूपेण केवलं न स्थितमस्ति संस्कृतभाषामाध्यमेन संस्कृतभाषायां विद्यमानस्य ज्ञानस्य आधारेण भारतस्य नवनिर्माणं कर्तव्यम् चिन्तनम् आरब्धम्
परंतु स्थिति का अस्ति इति पृच्छति चेत द्विधा अपि विचारास्सन्ति आशादायक विषयाः अपि सन्ति चिंतनीय विषयाः अपि सन्ति कन्नड भाषायां वदति किल खर्जूर हण्णादाग अग्रे किं कागे बायल्ली हुण्णु इति किञ्चित् उक्तिः अस्ति इति मे खर्जूर हण्णादाग कागे बायल्ली हुण्णायितु इति इदानीं विश्वे सर्वत्र संस्कृत विषये इदानीं पुनरासक्तिः उत्पन्ना बहु डिमांड आरब्धम् भिन्न भिन्न देशेभ्यः अपि डिमांड आगच्छति एतादृश शिक्षकं प्रेषयतु एतादृश शिक्षकं प्रेषयतु तेषां स्पेसिफिकेशन्स् भवति हिमाचल प्रदेशे धर्मशालायां सेंट्रल यूनिवर्सिटी अस्ति तत्रत्य वैस चांसलर वदति अहं हिस्ट्री एमए संस्कृत माध्यमेन पॉलिटिकल साइंस एमए संस्कृत माध्यमेन एवं सोशल साइंस एमए संस्कृत माध्यमेन कारयितुम् इच्छामि अध्यापकान् ददातु संस्कृत माध्यमेन पॉलिटिकल साइंस पाठयिता अध्यापक अस्माकं समीपे तत्र पुनः क्वालिफिकेशन नेट एमए भवेत् नेट भवेत् जनाः नास्ति अस्माकं समीपे द्विवर्षतः सः पोस्ट सैंक्शन कारयित्वा उपविष्टवान् अध्यापकाः लभ्येरन् इति चिन्तयित्वा इदानीं पश्यामश्चेत् दिनेश कामत् महोदयः अध्यापकान् दातुं न शक्नुवन् अस्ति उदाहरणार्थम् उक्तवान् एतादृश बहु परिस्थितिः अस्ति देशे सर्वत्र बहुषु विश्वविद्यालयेषु अथवा बहुषु संस्थानेषु देशे विदेशे च यादृशाः जनाः अपेक्षिताः तादृशाः जनाः न लभ्यन्ते विद्यमानानामपि स्तरं पश्यति चेत् स्तरह्रासः संस्कृतेन साहित्यनिर्माणं करणीयं लेखनसमर्थाः कति सन्ति भवतु परन्तु एवं परिस्थितिरस्ति इति कारणेन वयं चिन्ताक्रान्ताः न स्मः सः अपि एकः अंशः बहवः अवसराः सन्ति कन्नडस्य अवसरशब्दः न अवसरः इत्यस्य कन्नडभाषायाम् अवकाशः इति शब्दः प्रयुज्यते हिन्दीक्षेत्रे अवकाशः इत्युक्ते विरामः इत्यर्थः भवतु तत्र संस्कृते अवसरः योग्यः वा अवकाशः योग्यः वा इदानीं भव अपि भ्रमः जातः सदवकाशाः बहवः सन्ति इदानीं संस्कृतस्य कृते बहुत्र संस्कृतम् आनेतुं शक्नुमः अपारः अवसरः तर्हि अत्र ये उपविष्टाः वयं स्मः ये स्मः अहं चिन्तयामि अत्र उपविष्टाः वयम् इतरभिन्नाः अतः एव अद्य अत्र स्मः सामान्यचिन्तकाः न संस्कृतप्रेममात्रम् अस्माकं न संस्कृतप्रेम्णा सह देशप्रेम अस्ति जीवने किञ्चित् करणीयम् इति चिन्तनम् अस्ति संस्कृतार्थं किञ्चित् करणीयम् देशार्थं किञ्चित् करणीयम् धर्मार्थं किञ्चित् करणीयम् अतः वयमत्र आगतवन्तः वयं भाषण संस्कृतेन भाषणकर्तारः केवलं न संस्कृताय कार्यकर्तारः अपि जीवने स्वार्थं केवलं प्रधानं कृत्वा चिन्तनं न कुर्मः ध्येयं प्रधानं कृत्वा लोकसुखं प्रधानं कृत्वा जनहितं प्रधानं कृत्वा कार्यं प्रधानं कृत्वा अपि चिन्तनं कुर्मः भगवता अस्मभ्यं बहु किमपि दत्तं
पुनः मया अपि दातव्यम् इति वयं चिन्तयामः। यावत् मया प्राप्तं तदपेक्षया अधिकं दातुं चिन्तनीयं प्रयतनीयं इति वयं चिन्तयामः। अतः वयम् इतरभिन्नाः। इतरेषाम् उपदेशापेक्षया स्वयं करणं वरम् इत्यपि वयं चिन्तयामः। अतः वयम् इतरभिन्नाः। संस्कृतभाषणे आनन्दम् अनुभवामः, संस्कृतभाषणे वयं कर्तव्यम् अनुभवामः, वयं संस्कृतभाषणे धर्मम् अनुभवामः। अतः वयम् इतरभिन्नाः। संस्कृतसम्भाषणम् आरम्भः, संस्कृतेन लेखनं प्रगतिः, संस्कृतेन चिन्तनं लक्ष्यम्। अतः वयम् इतरभिन्नाः। संस्कृतभाषणं केवलं सामान्यव्यवहारे न, संस्कृतभाषा पुनः गृहभाषारूपेण, मातृभाषारूपेण, लोकभाषारूपेण, शिक्षामाध्यमभाषारूपेण, लोकसम्पर्कभाषारूपेण, तकनीकी भाषारूपेण पुनः विकासः भवेत् इति वयं न केवलम् इच्छामः अपि तु विश्वसिमः एकस्मिन् दिने भवेत् इति। अतः वयम् इतरभिन्नाः। तर्हि एतादृशाः वयं ये अत्र स्मः, अस्माकं किञ्चन विशिष्टं कर्तव्यं भवति। तत् कर्तव्यं किम्? न केवलं मया संस्कृतभाषा ज्ञातव्या, न केवलं मया संस्कृतभाषया सम्भाषणं करणीयम्, न केवलं मया प्रतिमासं सम्भाषणसन्देशः पठनीयः, न केवलं मया कोविदशिक्षाप्रवेशकोविदपर्यन्तं पुस्तकानि पठनीयानि, अपितु संस्कृतभाषायां मया शुद्धता प्राप्तव्या, संस्कृतभाषायां धाराप्रवाहिता प्राप्तव्या, संस्कृतभाषायां मया शब्दसम्पत्तिः प्राप्तव्या, संस्कृतभाषायां विद्यमानं ज्ञानं आसादनीयम्, संस्कृतभाषाम् अहं केवलं न सम्पादयामि अपि तु सर्वानपि पाठयामि, तदर्थं समयं ददामि, तदर्थं श्रमं करोमि, तदर्थं विरामं ददामि, अर्थात् विरामकालं, विरामदिनानि तदर्थं ददामि, तदर्थं प्रवासं करोमि, तदर्थं जनानां सम्पर्कं करोमि, तदर्थं मम परिचयाणाम् उपयोगं करोमि, तदर्थं मम बुद्धेः प्रयोगं करोमि, तदर्थं जीवनं, तदर्थं किमर्थं, तदर्थं किं तत्? संस्कृतं राष्ट्रं, लोकसुखं किं तत्? विश्वकल्याणस्य चिन्तनं किं तत्? धर्मसंस्थापनस्य चिन्तनं किं तत्? त्यागपरम्परायाः, ज्ञानपरम्परायाः पुनरुज्जीवनं, तदर्थं चिन्तनं, तदर्थं जीवनं, तदर्थं कार्यं, तदर्थं श्रमः, तदर्थं जीवनस्य एकैक प्रयत्नः, तदर्थं एकैक क्षणस्य उपयोगः, तदर्थं समययापनेन एव सुखम् आनन्दः। तात्पर्यम् तर्हि तथा यदि वयं चिन्तनं कुर्मः, केवलं विचारमात्रं न, सर्वैः सम्भूय अस्माभिः योजनारूपेण कार्यं करणीयम्। अद्य उदाहरणार्थम् अत्र चिन्तनं यदि क्रियते, वास्तविकम् अस्माभिः कथं चिन्तनं करणीयम्,
इदानीम् अत्र पश्यामः चेत् अहं किमपि नेगेटिव् रूपेण वदामि इति मा चिन्तयतु. कर्तुं चिन्तनार्थम् एकं विचारम् उपस्थापयामि. अस्माकं कर्तव्यम् अग्रिमकार्यम् अहं वदामि. भाषण मम आरम्भानन्तरम् एवं दृष्टिं पातितवान्. वयसः अनुपातं स्वीकरोमि चेत् अत्र एम्प्लायिड् जनाः सन्ति, रिटायर्ड् जनाः सन्ति. कालेज् गोयिङ्ग्, स्कूल् गोयिङ्ग् परिमाणं न्यूनमस्ति. आत्मावलोकनार्थम् अहं वदामि. इदानीं भारतस्य जनसङ्ख्यां स्वीकरोतु. यूथ् मेजारिटि अस्ति बहुशः न वा? युव अर्धांश 40-50% 30-65%. हा, भारतस्य जनपातानुगुणम् अत्र इदानीम् अस्माकं संख्या नास्ति, उपस्थितिः नास्ति. रेशु प्रपोर्शन् 65% रेप्रसेण्टेशन् अत्र न्यूनमस्ति, 35% रेप्रसेण्टेशन् अधिकमस्ति. तर्हि किं करणीयम्? अस्मान् संस्कृतम् अद्य सः यः समूहः अस्ति तस्य कनेक्ट् कथं भवेत्? उपायाः अस्माभिः चिन्तनीयाः. कथं कनेक्ट् भवति? इदानीं सद्यः प्रकाशितवार्ताः भवन्तः पश्यन्तु समाचारपत्रेषु, वार्तापत्रेषु. तत् द्रष्टव्यं चेत् गूगल् मध्ये भवन्तः गूगल् कुर्वन्तु. संस्कृति इति स्थापयित्वा वार्ताणाम् एतदागच्छति. उद्घाट्य पश्यतु. टैम्स् आफ् इण्डिया, एक्स्प्रेस्, भिन्नभिन्नपत्रिकासु संस्कृतविषये यत् न्यूस् आर् फीचर् आर्टिकल्स् प्रकाशितानि, तत्र चित्रं किं भवति? गतपञ्चाशत् वर्षेषु यानि प्रकाशितानि सन्ति तेषु सर्वेषु भवन्तः द्विविधम् एव चित्रं द्रष्टुं शक्नुवन्ति. एकं चित्रं वृद्ध ऋषिः अथवा कोऽपि तस्य वैदिकवटवः, तत् कोऽपि अथवा पुरोहितः. समीचीनं, तत्र किमपि अस्माकम् एतन्नास्ति, दुःखं नास्ति. अहं केवलं विषयं वदन्नस्मि. वेदपाठशालायाः चित्रम् एकं. द्वितीयं चित्रं मेनुस्क्रिप्ट्, पाण्डुलिपि, मेनुस्क्रिप्ट् लीफ्, प्राचीन अक्षराणि. द्विविधमेव चित्रं. दिस् इस् द ब्राण्ड् इमेज् आफ् संस्कृतं टुडे. जनमनसि विद्यमानं संस्कृतचित्रम् एतत्. कथं तस्य परिवर्तनं करणीयं? तदपि अस्माभिः चिन्तनीयम्. अहम् उदाहरणद्वयं वदामि. गुजरात् मध्ये पूर्वम् अष्टमकक्षातः संस्कृतम् आसीत्. संस्कृतभारतीप्रयत्नेन षष्ठकक्षातः संस्कृतशिक्षणस्य प्रारम्भः अभवत् दशवर्षपूर्वम्. यदा षष्ठकक्षायाः प्रथम संस्कृतपाठ्यपुस्तकस्य निर्माणम् अभवत्, तस्य नूतनपुस्तकरचना अनन्तरं तस्य प्रिण्ट् रेडी, यदा हार्ड् कापि सज्जम् अभवत्, कवर् डिसैन् सहितं तस्य डेम्मि फार्मेट् मुख्यमन्त्री, तदानीन्तनमुख्यमन्त्री नरेन्द्रमोदी पुरतः गतं टेबल् मध्ये दृष्टवान्. कवर् डिसैन् मध्ये किमासीत्? एकः वटवृक्षः, वटवृक्षस्य अधः अशीतिवर्षीयवृद्ध श्वेतश्मश्रुल वृद्धगुरुः, पुरतः चत्वारः वटवः विद्शिखा, तत् एतत् इत्यादि इत्यादि. समीचीनम्. अहं शिखायाः उपहासं न कुर्वन् अस्मि, सः विषयः न. नरेन्द्रमोदी साक्षात् दृष्ट्वा पृष्टवान्, किमर्थम् एतत् पुस्तकं, किमर्थम् अत्र कवर् डिसैन्, एतत् किमर्थम्?
अत्र एक कंप्यूटर लैब चित्रम ददातु तत्र षष्ठ कक्षा छात्राः उपविष्टवन्तः कंप्यूटर स्क्रीन मध्ये अष्टाध्यायी दृश्यते पाणिनि सूत्राणि एतादृश चित्रम ददातु सह जानाति वेयर टू कनेक्ट हाउ टू कनेक्ट यूथ सह षष्ठ कक्षा छात्राणां यदि कनेक्ट भवेत तर्हि तदनुगुण विजुअल्स अपेक्षितम् अतएव सः प्रधानमंत्री अपि अभवत् दशवर्षेषु स्मृति ईरानी महोदय इदानीं टेक्सटाइल मिनिस्ट्री मध्ये अस्ति सा आहूतवती दश दिन पूर्वं शास्त्रीजी तुरंत आ जाए शीघ्र आगछत मन से विचार गतवान तस्याः किमपि संस्कृताय किमपि करणीयम् इति तस्याः बहु किमपि कर्तुं न शक्तवती सर्वं बहु चिन्तितवती सर्वं मध्ये स्थगितम् अभवत् परिवर्तनम् अभवत् अतः किमपि करणीयम् इति आहूय सा उक्तवती संस्कृतार्थं किमपि करणीयम् किं करोमि इति तत्र अहं किं चिन्तयामि सा टेक्सटाइल मिनिस्ट्री मध्ये अस्ति टेक्सटाइल रिलेटेड किमपि करणीयम् इति आइडिया दातव्यम् इति तस्याः अपेक्षा स्यात् इति तत्र फैशन डिजाइन यदा कारयति तत्र किमपि संस्कृतस्य किमपि स्थापयामः नहीं नहीं मेरा वो तो अलग विषय है मेरा टेक्सटाइल यानी वीवर्स काम ज्यादा है वो जब होगा मैं कराता हूँ फैशन स्टेटमेंट कराता हूँ वो अलग विषय है वो नहीं संस्कृत के लिए आपके लिए मुझे कुछ करना भवती वदतु इति तदा तस्याः किमपि विचारः आसीत् सर्वत्र यूथ कनेक्ट भवेत् संस्कृतस्य अथवा अद्य यूथ आइकॉन्स रूपेण ये सन्ति तादृशाः ग्रहीतव्याः गृहीत्वा ते कार्यक्रमे आनेतव्याः देशे प्रमुख दश नगरेषु एतादृश यूथ आइकॉन्स संस्कृत कार्यक्रमे आगत्य तत्र एक संस्कृत विषयक अनुराग दर्शक किमपि एतत् कुर्युः किञ्चित् पश्यतु देशे एवं चिन्तयितारः सन्ति अद्य बहवः इस काम में मुझे क्या करना है बताइए सन्ति जनाः उदाहरणम् एतदर्थम् उक्तवान् यत् अस्माभिः अपि स्वस्व स्थाने कार्यक्रम आयोजन समये एतदपि चिन्तनीयम् आहत्य जनमानसे संस्कृतं प्रापयितुं तं तं वर्गं मनसि निधाय जनानां सहसः वर्गः गणः यः अस्ति आयुषः अनुसारं वृत्ति अनुसारं विषयानुसारं कार्यानुसारं भिन्न भिन्न प्रकारेण चिन्तनं कृत्वा तेषां तेषां रोचकं कथं भवेत् तद् रुचिवस्तु विशेष द्वारा संस्कृत दानाय प्रयत्नः इति एवं किमपि भवितुम् अर्हति वा नूतन प्रकारेण चिन्तनं नूतन प्रकारस्य कार्यक्रमः पाठनं संस्कृतस्यैव उदाहरणं भिन्नं भिन्नं भवति तथा पाकः शर्करायाः एव पाकः परन्तु भिन्नः भिन्नः पाकः भवितुम् अर्हति शर्करायाः तद्वत् अस्माभिः कार्यक्रमाणां रूपरेखा करणीया सर्वेषां कनेक्ट यथा भवेत् तथा चिन्तनं करणीयम् पुनश्च जनाः शब्दानां वाक्यानां अनुसरणं न कुर्वन्ति जनाः अस्माकं कृत्याः अनुसरणं कुर्वन्ति कृति शब्दः न कृतिः अस्माकं जीवनस्य उदाहरणानि भवान् कार्यं करोतु इति अर्धघण्टा भाषणं करोतु तत्तस्य प्रेरणायै न भवति
परंतु भवान स्वयं अर्धघंटा कार्यम करोतु तत्तस्य प्रेरणा यही भवति। एवं अत्र विद्यमानाः वयं सर्वे अपि इदानीं कार्यं कुर्वन्तः स्मः, परंतु इतोप्य अधिकं समर्पणेन अधिकं परिश्रमेण अधिकं समयदानेन एवं यदि यदा कार्यं कुर्मः तदस्माकं उदाहरणं सर्वेषां प्रेरणायै भवति। पुनः भिन्न भिन्न उदाहरणं, गृहे संस्कृत व्यवहारस्य उदाहरणं, विद्यालये संस्कृत भाषा माध्यमेन पाठनस्य उदाहरणं। उदाहरणार्थं गुजरात मध्ये डीसा मेहसाणा जिल्ला मध्ये डीसा इति नगरे एक बालिका विद्यालये माध्यमिक विद्यालये एका शिक्षिका जाह्नवी बेन शुक्ला सा संस्कृत भाषा भारत्याः प्रशिक्षण वर्गम आगतवती, प्रशिक्षण प्राप्तवती, संभाषण शिबिराणि चालयितुम् आरब्धवती। तत् शिबिरस्य या पाठन पद्धति अस्ति तामेव पाठन पद्धतिं स्वविद्यालये कक्षायां अष्टम कक्षायां पाठयितुम् आरब्धवती। छात्राणाम् उत्साहं दृष्ट्वा छात्राणाम् अधिकः पाठः करणीयः इति, परन्तु कालावधि अधिकः न लभ्यते, छात्रान् केवलम् एतावद् उक्तवती सार्ध अष्टवादने विद्यालयस्य आरम्भः भवति, अहं तु अष्टवादने प्रतिदिनम् आगच्छामि, ये इच्छन्ति आगच्छन्तु। सर्वे छात्राः आगमनम् आरब्धवन्तः अर्धघण्टा पूर्वम्। छात्रा भी बालिका भी सह सा एवमेव अर्धघण्टा अनौपचारिकरूपेण वार्तालापं कुर्वती कुर्वती द्वित्रमासेषु अष्टमकक्षा छात्रान् सर्वान् धाराप्रवाह संस्कृत भाषण समर्थान् कृतवती। अनन्तरं नवमकक्षायाः, अनन्तरं दशमकक्षायाः, सामान्यतः अष्टमासकालावधौ विद्यालयस्य 400 छात्राः अपि संस्कृतेन भाषण समर्थाः अभवन्। यः जिल्ला शिक्षा अधिकारी आसीत् सः केनचित् कारणेन किमपि एक एजुकेशन कमिशनर कृते रिपोर्ट मध्ये तत् प्रेषितवान्। एजुकेशन कमिशनर द्रष्टुम् आगतवती, दृष्ट्वा प्रभाविता सा स्टेट एजुकेशन कमिशनर यदा अहमदाबाद गतवती किमपि कॉन्फरेंस आसीत् तत्र गवर्नर आसीत् गवर्नर समीपे उक्तवती एवम् अस्ति एक कुत्र कुत्र उत्तमं किमपि अस्ति इति यदा चर्चा समये एतद् गवर्नर आगत्य दृष्टवान्। गवर्नर आगच्छति इति शिक्षामंत्री आगतवती, दृष्ट्वा एतावत् ते प्रभाविताः। तस्य परिणामः कः अभवत्? तावत् पर्यन्तं गुजरात मध्ये अष्टमकक्षातः संस्कृतमासीत्, तत्र निर्णयः अभवत् षष्ठकक्षातः संस्कृतपाठस्य आरम्भं कुर्मः। तत्रैव घोषणा अभवत् षष्ठकक्षातः संस्कृत आरम्भः। पाठयितुं शिक्षकाणां प्रशिक्षणं, तदनन्तरं 38 जिल्ला केन्द्रेषु जिल्लायाः सर्व शिक्षकाणां प्रशिक्षणं, भिन्न भिन्न कार्यक्रमाः। अत एव नूतन पुस्तकं संस्कृत माध्यमेन शिक्षणस्य आरम्भः अभवत्, तस्य परिणामत एव अनन्तरं सोमनाथ संस्कृत विश्वविद्यालय स्थापना अभवत् गुजरात मध्ये। बहु दूरगामी, कुतः आरम्भः अभवत्? एका शिक्षिका एकम् उदाहरणम् उपस्थापितवती, विद्यालये संस्कृत माध्यमेन पाठयित्वा 400 एकवर्षकालावधौ 400 छात्रान् संस्कृत भाषण समर्थान् कृतवती, परिणामतः समग्र प्रांते परिवर्तनम् आगतम्। उदाहरण उपस्थापनम्। अत्र विद्यमानाः वयम् एतावन्तः यदि चिन्तयामः, अत्र 400 जनाः स्मः वयम्, 400 उदाहरणानि उपस्थापयामः, कीदृशम् अद्भुतं परिवर्तनं भवितुम् अर्हति। भिन्न भिन्न उदाहरणानि, 10 जनाः प्रयोगरूपेण स्वीकुर्वन्ति,
भगवद्गीताम् अहम् दैनंदिन जीवने मम व्यवहारे आचरणे समये गीतास्थ विचाराणां प्रयोगं कृत्वा अहम् तत्र सफल जीवनं कथं कर्तुं शक्यते इत्यस्य उदाहरणं भवामि. वदन्ति किल एन्शियंट सॉल्यूशंस फॉर मॉडर्न प्रॉब्लम्स, तथा भगवद्गीता द्वारा मॉडर्न प्रॉब्लम्स कृते गीता सॉल्यूशंस किम किम. व्यक्ति जीवने, कुटुंब जीवने, वृत्ति जीवने, संघटन जीवने, समाज जीवने, सर्वविध जीवनेषु याह याह नित्य जीवने, गृहे, कार्यालये, संघटने, समाज कार्ये, भिन्न भिन्न कार्येषु, सामान्य दिनेषु याः समस्याः उत्पद्यन्ते तासां निवारणाय भगवद्गीतातः उपायाः के. एतदेव मम अग्रिम एकवर्षस्य वर्षद्वयस्य अध्ययनस्य प्रयोगस्य प्रयत्नस्य विषयः इति केचन स्वीकुर्वन्ति इति चिन्तयतु. तद्वारा अपि उदाहरणम् उपस्थापयितुं शक्यते. अस्मासु कस्यचित् अर्थशास्त्र विषये रुचिः अस्ति, एकनामिक्स् विषये रुचिः अस्ति. भारतस्य यावन्तः अर्थशास्त्रिणः सन्ति, अर्थशास्त्रिणः नाम पृच्छति चेत् एकं नाम वयं सर्वे वक्तुं शक्नुमः. किं नाम वदतु? चाणक्य. वयं सर्वे, अन्यत् नाम वदतु? कामन्दकः द्वितीयं, तृतीयं शुक्रः, पुनः बृहस्पतिः, नारदः. समीचीनं, जानन्ति. एकविंशत्यधिक विख्याताः अर्थशास्त्रज्ञानां कृतयः उपलभ्यन्ते, परन्तु अद्य अधीतवन्तः के सन्ति? केऽपि न सन्ति. अस्तु, कर्तुं योग्यमेव वदामि. इदानीं तु अस्माकं तु विद्यार्थीजीवनं समाप्तं. बहुशः अत्र विद्यमानानां बहूनाम् अपत्यानामपि अध्ययनकालः समाप्तः स्यात्. इदानीं पौत्राणां पौत्रीणां कालः आगतः अध्ययनस्य. किं वयम् अस्माकं गृहे ये सन्ति बालाः तान् प्रेरयितुं शक्नुमः यत् भवान् भवतः भविष्यत्काले संस्कृतम् आधुनिक अर्थशास्त्रं प्राचीन अर्थशास्त्रम् उभयम् अधीत्य अर्थशास्त्र क्षेत्रे नवसिद्धान्तम् उपस्थापयतु. एकं प्रेरयामः यत् भवान् आधुनिकगणितमपि पठतु, प्राचीनभारतीयगणितमपि पठतु, वराहमिहिरं, लीलावतीं, वाचस्पतिं सर्वानपि पठतु, प्राचीनगणितमपि पठतु, आधुनिकगणितमपि पठतु, तस्मिन् क्षेत्रे भवान् उदाहरणं भवतु, अग्रेसरः भवतु. एवम् अस्माकं ये बालास्सन्ति तानपि प्रेरयामः, तानपि सज्जीकुर्मः. अथवा अस्माकं क्षेत्रे दशजनान् स्वीकरोतु, तेभ्यः आधुनिकगणितमपि पाठयतु, प्राचीनगणितमपि पाठयतु, तस्य प्रयोगान् करोतु. एवं प्रकारेण वयं नानाविधप्रयोगान् कर्तुं शक्नुमः. इदानीं सः कालः आगतः अस्ति यत् एतत् यत् संस्कृतसम्भाषण आन्दोलनमस्ति, एतस्मात् आन्दोलनात् इदानीं द्वितीयं सोपानम् अस्माभिः गन्तव्यम्, वैचारिक आन्दोलनं करणीयं, तत्र नवनिर्माणं करणीयं, तस्मिन् क्षेत्रे अस्माभिः जनाः अग्रे नेतव्याः. एवं प्रकारेण एतस्य कार्यस्य इतोपि बहुषु मुखेषु एतस्य विकासः अस्माभिः करणीयः. एवं कृत्वा अस्माभिः संस्कृतभाषामाध्यमेन भारते पुनः नवविचारतरङ्गाः उत्पादनीयाः, भारते पुनः वैचारिकक्षेत्रे संस्कृतस्य पुनः तत्र उपादानं स्यात्, प्रदानं स्यात्, योगदानं स्यात्, कॉन्ट्रिब्यूशन् स्यात्, तथा अस्माभिः राष्ट्रनिर्माणकार्ये पुनः संस्कृतभाषामाध्यमेन बहु किमपि योगदानं कार्यं करणीयं. सः कालः इदानीम् आगतः, तदर्थम् अस्माभिः बहुषु मुखेषु चिन्तनं करणीयम्. एतावदेव मम